वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अद्य नवेति विभाषा इति सूत्रस्य प्रथमः अंशः मया अध्याप्यते। भवतां सौकर्याय अस्मिन् पाठे ये मुख्याः अंशाः वर्तन्ते तान् अधिकृत्य संग्रहेण वदामि। प्रथमतः उपोद्घातः मया उच्यते। अस्मिन् पाठे सूत्रस्य अर्थः विव्रियते सिद्धान्तकौमुदीरीत्या। नवेति विभाषायाम् अर्थसंज्ञाकरणम् इति प्रथमतः वार्तिकं भाष्ये उक्तं। न कर्तव्यं नाम अर्थसंज्ञाकरणं नैव कर्तव्यम् इति न अयमर्थो लभ्यते इति। लोकतः इति अनन्तरं वार्तिकं। लोकतः अयमर्थो लब्धः इति। समानशब्दप्रतिषेधः इति वार्तिकं। न वा विधिपूर्वकत्वात् प्रतिषेधसम्प्रत्ययो यथा लोके इति वार्तिकं। विध्यनित्यत्वमनुपपन्नं प्रतिषेधसंज्ञाकरणात् इति वार्तिकं। सिद्धन्तु प्रसद्य प्रतिषेधात् इति वार्तिकं। विधिप्रतिषेधयोः युगपद्वचनानुपपत्तिः इति पूर्वपक्षः। सिद्धन्तु पूर्वस्योत्तरेण बाधितत्वात् इति समाधानम्। उभयत्र विभाषासु प्रतिषेधेन समीकृते विषये तं बाधित्वा पश्चाद्विकल्पः प्रवर्तते यथा विभाषाश्वेः। एते अंशाः अस्मिन् पाठे प्रधानांशाः भवन्ति। इदानीम् अस्य सूत्रस्य उपोद्घातः संग्रहेण मया उच्यते। निषेधविकल्पयोः विभाषासंज्ञा स्यात् इति साधारणतः सिद्धान्तकौमुद्याम् अर्थः वर्णितः। इदानीं महाभाष्ये नवेति विभाषायाम् अर्थसंज्ञाकरणम् इति वार्तिकं प्रवृत्तम्। नवेति विभाषायाम् अर्थस्य संज्ञा भवति इति वक्तव्यम् इति वार्तिकस्य अर्थः। अन्यथा किं भवति? स्वन्रूपं शब्दस्याशब्दसंज्ञा इति शास्त्रेण शब्दस्य स्वं रूपं संज्ञी शब्दशास्त्रे या संज्ञा तां विना इत्युक्तत्वात् अत्र न शब्दस्य वा शब्दस्य च विभाषा संज्ञा स्यात्। अस्माकं तु किमिष्टं? न शब्दार्थस्य वा शब्दार्थस्य च विभाषा संज्ञा इष्टा। परन्तु शब्दयोः नवेति शब्दयोः विभाषा संज्ञा प्राप्नोति। अतः तद्वारणार्थम् अर्थसंज्ञाकरणं कर्तव्यम् इति वार्तिककारैः प्रोक्तम्। न कर्तव्यम् इति अनन्तरम् उक्तम्। अर्थसंज्ञाकरणं नैव कर्तव्यम् इति न अयमर्थो लभ्यते इति। तत्र नवेति विभाषा इत्यत्र इति शब्दः अस्ति। न इति वा इति अर्थात इति शब्दयोगात् न शब्दार्थः वा शब्दार्थः अत्र गृह्यते। कथं? लोकतः यथा गवित्ययमाः इति उदाहरणं दत्तं महाभाष्ये। कथमत्र समन्वयः इति तस्य अंशस्य अध्यापनसन्दर्भे अहम् अवश्यं वदिष्यामि। अनन्तरं समानशब्दप्रतिषेधः इति वार्तिकम् आरब्धम्। समानशब्दानां प्रतिषेधो वक्तव्यः। न वा कुण्डिका न वा घटिका इत्यादौ न वा शब्दः वर्तते। नूतनत्वं भासते तत्र तादृशसमानशब्दानां प्रतिषेधो वक्तव्यः इति। न वा विधिपूर्वकत्वात् प्रतिषेधसम्प्रत्ययो यथा लोके इति अनन्तरं वार्तिकम् आरब्धं। न वा समानशब्दानां प्रतिषेधो नैव वक्तव्यः। विधिपूर्वकत्वात्
प्रतिषेधसम्प्रत्ययः यथा लोके तत्र किञ्चिदुक्त्वा अनन्तरं न इत्युच्यते तत्र विधिपूर्वकत्वात् प्रतिषेधस्य सम्प्रत्ययः यथा लोके इति तत्र वार्तिकं वर्तते। अस्य वार्तिकस्य सम्पूर्णः अर्थः तस्य अंशस्य अध्यापनसन्दर्भे अहं वदिष्यामि। विध्यनित्यत्वमनुपपन्नं प्रतिषेधसंज्ञाकरणात् इति अनन्तरं वार्तिकं। तत्र विभाषाश्वेः इत्यादौ सम्प्रसारणं विभाषा भवति इत्युक्तौ सम्प्रसारणस्य अनित्यत्वं बोध्यते। कदाचित् सम्प्रसारणं कदाचित् असम्प्रसारणम् इति। शुशावा शुशुवतुः शुशुवुः, पुनः उच्यते शुशावा शुशुवतुः शुशुवुः, शिश्वाया शिश्वीयतुः शिश्वीयुः। एवं रीत्या विधेः अनित्यत्वं सम्प्रसारणस्य अनित्यत्वम् उच्यते। विध्यनित्यत्वमनुपपन्नं तच्च अनुपपन्नं प्रतिषेधसंज्ञाकरणात्। अयि भोः, नवाशब्दः प्रतिषेधवाचकः एकनिपातः एवञ्च प्रतिषेधसंज्ञाकरणात् कथं विधिः भवति, विकल्पः कथं भवति इत्युक्तौ सिद्धं तु प्रसद्य प्रतिषेधात् इति वार्तिकम् आरब्धं। किञ्चिदुक्त्वा न इत्युच्यते, अतः प्रसद्य प्रतिषेधात् इदं सिद्धं नाम विध्यनित्यत्वं सिद्धम् इति तत्र वार्तिकस्य अर्थः। पुनः विधिप्रतिषेधयोः युगपद्वचनानुपपत्तिः। विधिप्रतिषेधयोः युगपद्वचनं कथं वा वक्तुं शक्यते? सिद्धं तु पूर्वस्योत्तरेण बाधितत्वात् इति। पूर्वस्य उत्तरेण बाधितत्वात् इदं युगपद्वचनं सिद्धम्, अर्थात् शुशावा शुशुवतुः शुशुवुः, शिश्वाया शिश्वीयतुः शिश्वीयुः इति सिद्धं भवति। तदेव उक्तम् उभयत्र विभाषासु प्रतिषेधेन समीकृते विषये तं बाधित्वा पश्चाद्विकल्पः प्रवर्तते इति भाष्ये उक्तं। यथा विभाषास्वेः इति उदाहरणमपि दत्तम्। इदानीं सिद्धान्तकौमुदीरीत्या अस्य सूत्रस्य अर्थः वर्ण्यते। अस्य सूत्रस्य प्रवृत्तौ किं बीजम् इति प्रथमतः मया उच्यते। मेध्यः पशुरनड्वान् विभाषितः इत्यादि याज्ञिकप्रयोगे विभाषा शब्दः केवल विकल्पे दृष्टः। इह तु शास्त्रे निषेधः विकल्पश्चेति द्वयं मिलितं विभाषा शब्दार्थयेति बोधयितुम् इदं सूत्रम् आरभ्यते। इति शब्दाभावे स्वन्रूपं शब्दस्याशब्दसंज्ञा इति शास्त्रेण शब्दयोरेव ग्रहणं स्यात्। तत्र उदाहरणं मया प्रदर्श्यते। तत्र अग्नेर्ढको इत्यादि सूत्राणि वर्तन्ते। तत्र अग्नि शब्दः स्वीक्रियते वा अग्निशब्दार्थः स्वीक्रियते वा इति तत्र सन्देहः अस्ति। परन्तु शब्दार्थात् ढक् प्रत्ययः अनुपपन्नः इति कृत्वा तदर्थबोधक शब्दानां ग्रहणे यस्य कस्यापि शब्दस्य ग्रहणं स्यात्। वन्यर्धकस्य शब्दस्य हुतासन शब्दस्य ग्रहणं स्यात्, वन्यशब्दस्य ग्रहणं स्यात्, अग्निशब्दस्य ग्रहणं स्यात्। अतः अस्मिन् शास्त्रे इदं सूत्रं प्रवृत्तं स्वन्रूपं शब्दस्याशब्दसंज्ञा। शब्दस्य स्वं रूपं संज्ञी, शब्दशास्त्रे या संज्ञा तां विना। इदानीम् अग्नेर्ढको इति सूत्रं वर्तते इत्युक्तं किल। तत्र अग्निशब्दः संज्ञा कस्य? स्वस्य रूपस्य। अकार गकार नकार इकार रूप आकार विशिष्टः यः अग्निशब्दः वर्तते तत्र तस्य रूपस्य संज्ञित्वं शब्दस्य स्वं रूपं संज्ञी। शब्दशास्त्रे या संज्ञा तां विना। अतः
अग्नेर्ढक् इत्यत्र तादृश अग्निशब्दः एव ग्राह्यः, अतः न काप्यनुपपत्तिः इत्युक्तम्। एवमेव नवेति विभाषा इत्यत्रापि न शब्दः वा शब्दः ग्राह्यः स्यात्। नाम न शब्दस्य वा शब्दस्य च विभाषा संज्ञा स्यात्। विभाषा संज्ञायां को दोषः इत्युक्तौ तदानीं विभाषा श्वेः इत्यादौ नवा शब्दौ आदेशौ स्याताम्। श्वेः विभाषा भवति इत्युक्तौ नवा शब्दौ आदेशौ स्याताम्। तच्च अनुपपन्नं नेष्टम्। अतः अत्र इति शब्दः कृतः पाणिनि महर्षिणा। एवञ्च इति शब्दकरणे स च इति शब्दः प्रत्येकं सम्बध्यते इति कृत्वा नवा शब्दार्थौ निषेधविकल्पौ अत्र गृह्येते इति न दोषः। एवञ्च सूत्रार्थः अयं सम्पन्नः भवति निषेधविकल्पयोः विभाषा संज्ञा स्यात् इति। नवेति विभाषायाम् अर्धसंज्ञाकरणम् इति वार्तिकस्य महाभाष्यरीत्या कश्चन विचारः प्रवर्तते। नवेति विभाषायाम् अर्धस्य संज्ञा कर्तव्या इति वार्तिकस्य अर्थः। नवा शब्दस्य यो अर्थः तस्य विभाषा संज्ञा भवति इति वक्तव्यम्। शब्दसंज्ञायां ह्यर्धा सम्प्रत्ययो यथान्यत्र इति वार्तिकम्। शब्दसंज्ञायां सत्याम् अर्धसम्प्रत्ययः, अर्धस्य असम्प्रत्ययः नाम सम्प्रत्ययो न भवति यथान्यत्र। यथान्यत्र अन्यत्रापि हि शब्दसंज्ञायां शब्दस्य सम्प्रत्ययो भवति नार्धस्य। क्वान्यत्र इति चेदुच्यते। दाधाघ्वदाप् तरप्तमपौघः इति। तत्र दाधाघ्वदाप् इति सूत्रेण घुसंज्ञा विधीयते। केषां दारूपाणां धारूपाणाञ्च। एवं तरप्तमपौघः इति सूत्रेण घसंज्ञा विधीयते। कयोः घसंज्ञा तरप्तमपोः। एवञ्च घुग्रहणेषु घग्रहणेषु च शब्दस्य सम्प्रत्ययो भवति, अर्धस्य सम्प्रत्ययो नास्ति। एवमेव नवेति विभाषायाम् इति सूत्रेपि शब्दस्य सम्प्रत्ययः स्यात्, न शब्दस्य सम्प्रत्ययः स्यात्। वा शब्दस्य च सम्प्रत्ययः स्यात्। अतः सूत्रे अर्धग्रहणम् आवश्यकं वा इति भवति, अन्यथा शब्दस्य सम्प्रत्ययः स्यादिति। परन्तु सूत्रे अर्थग्रहणं नैव कर्तव्यम्। इति करणो अर्धनिर्देशः इति वार्तिकम्। इति करणः क्रियते सः अर्धनिर्देशार्थः भविष्यति, अन्यथा इति करणस्य वैयर्थ्यं स्यात्। अतः इति करणसामर्थ्यात् अत्र शब्दयोः ग्रहणं नास्ति, किन्तु अर्थयोरेव ग्रहणम्। न शब्दार्थस्य वा शब्दार्थस्यैव ग्रहणम्। अत एव निषेधविकल्पयोः विभाषा संज्ञा स्यात् इत्यर्थः सम्पन्नः। नवेति विभाषा इति सूत्रे इति न अयमर्थो लभ्यते इत्युक्तम्। नाम अर्धग्रहणं नैव कर्तव्यम्, अर्धग्रहणाभावेपि इति शब्दबलेन अत्र न शब्दार्थः गृह्यते वा शब्दार्थः गृह्यते इति उक्तम्। कथं? लोकतः इति वार्तिकम्। तद्यथा गौरित्ययमाह इति प्रयोगः।
गो शब्दं स्वस्मात् पदार्थात् प्रत्यावयति। सोऽसौ स्वस्मात् पदार्थात् प्रत्युतः या अर्ध पदार्थकता तस्याः शब्द पदार्थकः संपद्यते। एवमिहापि नवा शब्दात् इति करणः प्रयुज्यमानः नवा शब्दं स्वस्मात् पदार्थात् प्रत्यावयति। सोऽसौ स्वस्मात् पदार्थात् प्रत्युतः यासौ शब्द पदार्थकता तस्याः लौकिकम् अर्थं संप्रत्याययति। अर्थात् न वेति यद् गम्यते न वेति यत् प्रतीयते इत्यर्थः संपन्नो भवति। अयि भोः, तत्र इदं पश्यन्तु, गौरित्ययमाः इत्यत्र इति शब्दबलेन अर्धपरः सः गोशब्दः शब्दपरः अभूत्। एवं अस्मिन् शास्त्रे नवेति विभाषा इत्यत्र इति शब्दबलेन शब्दपरः नवा शब्दः अर्धपरः संपन्नः। अतः लोकत एव इदं सिद्धं। किं सिद्धम्? इति शब्दबलात् अयमर्थो लभ्यते इत्यंशः सिद्धः। समान शब्द प्रतिषेधः इति वार्तिकम्। समान शब्दानां विभाषा संज्ञा प्रतिषेधो वक्तव्यः इति वार्तिकस्य अर्थः। न वा कुण्डिका न वा घटिका इति प्रयोगाः वर्तन्ते। भोः, तत्र न वा शब्दः प्रयोज्यते। तत्र कुण्डिकायां घटिकायां च नूतनत्वं भासते नवा शब्द प्रयोगेण। एतेषां नवा शब्दानां विभाषा संज्ञायां को दोषः इत्युक्तौ, दक्षिणपूर्वस्यां शालायाम् इत्यादौ विभाषा दिक्समासे बहुव्रीहौ इति विभाषा सर्वनाम संज्ञा यदा क्रियते तदा किं भवेत्? अचिरकृतायां शालायां बोध्यायां विभाषा संज्ञायाः संप्रत्ययः स्यात्। तच्च नेष्टम् अस्मिन् शास्त्रे। अतः समान शब्द प्रतिषेधः वक्तव्यः। समान शब्दानां विभाषा संज्ञा प्रतिषेधः वक्तव्यः। एवञ्च तादृश शब्दानां विभाषा संज्ञायाः अभावे एतादृश अचिरकृतायां शालायाम् इत्याद्यर्थः न बोध्यते। न वा विधिपूर्वकत्वात् प्रतिषेध संप्रत्ययो यथा लोके इति वार्तिकम्। समान शब्दानां विभाषा संज्ञा प्रतिषेधः नैव वक्तव्यः। कुतः? विधिपूर्वकत्वात् इति समाधानम्। विधाय किञ्चित् न वा इत्युच्यते। न वा इत्युच्यते इत्युक्तौ तदर्थबोधकः विभाषा शब्दः उच्यते। एवञ्च विधाय किञ्चित् न वा इत्युच्यते इति हेतोः कस्य संप्रत्ययः भवति? प्रतिषेधवाचिनः संप्रत्ययः भवति। तद्यथा लोके ग्रामो भवता गन्तव्यो
न वा नेति गम्यते। अय्भोः लोके विलिंग निर्देशे प्रतिषेधवाचिनः संप्रत्ययः, समानलिंग निर्देशे प्रत्यग्रवाचिनः संप्रत्ययः। तद्यथा ग्रामो भवता गन्तव्यो नवः इति नवः इति समानलिंग निर्देशः यदि क्रियते, ग्रामः इति पुंलिंगे वर्तते, नवः इत्यपि पुंलिंगे प्रयोज्यते, तदानीं समानलिंग निर्देशे प्रत्यग्रः इति गम्यते। विलिंग निर्देशे तु ग्रामो भवता गन्तव्यो नवा इति यदि प्रयोज्यते तदानीं प्रतिषेधवाचिनः संप्रत्ययो भवति। इति चेत् उच्यते शास्त्रे तथैव व्याकरणे क्वचिदपि समानलिंग निर्देशः नास्ति, न क्रियते। तत्र विभाषा इत्यादि रूपेण प्रयोगः अस्ति, तत्र कुत्रापि समानलिंग निर्देशः नैव दृश्यते। विध्यनित्यत्वम् अनुपपन्नं प्रतिषेध संज्ञाकरणात् इति वार्तिकम्। अत्रायं पूर्वपक्षः ननु विध्यनित्यत्वम् अर्थात् विधेः विकल्पः नोपपद्यते। शुशावा शुशुवतुः शुशुवुः, शिश्वाया शिश्वीयतुः शिश्वीयुः। तत्र अस्माभिः किं क्रियते? विभाषाश्वेः इति सूत्रेण संप्रसारणं विभाषा भवति इत्युक्तौ संप्रसारण विधेः अनित्यत्वम् उच्यते अस्माभिः। इदम् अनित्यत्वम् अथवा अयं विकल्पः नोपपद्यते। प्रयोगद्वयं शुशावा शुशुवतुः शुशुवुः, शिश्वाया शिश्वीयतुः शिश्वीयुः इति प्रयोगद्वयं नोपपद्यते। कुतः इत्युक्तौ उच्यते अय्भोः प्रतिषेधस्य इयं विभाषा संज्ञा क्रियते। पश्यन्तु, नवेति विभाषा इत्युक्तं, नवा शब्दार्थस्य विभाषा संज्ञा इत्युक्तं, नवा शब्दः एकनिपातः प्रतिषेधवाची, तस्येह उपादानम्। एवञ्च तस्य शब्दस्य यो अर्थः प्रतिषेधवाचिनः नवा शब्दस्य यो अर्थः तस्य विभाषा संज्ञा स्यात् इत्यागतं किल। अर्थात् किमागतं? प्रतिषेधस्य इयं विभाषा संज्ञा इत्यागतम्। एवञ्च विभाषाश्वेः इत्यादि विभाषा प्रदेशेषु प्रतिषेधस्यैव संप्रत्ययः स्यात्। विधेः संप्रसारण विधेः संप्रत्ययः न स्यात् इति चेत् उच्यते सिद्धन्तु प्रसद्य प्रतिषेधात् इति। इदं विध्यनित्यत्वम् अथवा विधेः विकल्पः उपपद्यते। सिद्धमेतत् कथं? प्रसद्य प्रतिषेधात्। शास्त्रे अस्मिन् विधाय किञ्चित् नवा इत्युच्यते। तेन उभयं भविष्यति। विधिः भविष्यति, प्रतिषेधोऽपि भविष्यति। प्रतिषेधात् विधिः अनुमास्यते। प्रतियोगी प्रसक्तिं विना प्रतिषेधः कथं युज्येत? अतः प्रतिषेधात् विधिः अनुमास्यते, ततो विकल्पः शेष्यति इत्यर्थः। अतः विधेः विकल्पः उपपद्यते एव। विप्रतिषिद्धन्तु इति वार्तिकम् आरब्धं महाभाष्ये।
सिद्धन्तु प्रसद्य प्रतिषेधातिति वार्तिकेन किंचिद्विधाय न वा इत्युच्यते, अतः उभयं भविष्यति इत्युक्तम्। परन्तु विप्रतिषिद्धन्तु भवति। युगपत् एकविषययोः विधिप्रतिषेधयोः विरोधात्। कथं विप्रतिषेधः इत्युक्तौ उच्यते केनाभिप्रायेण प्रसजति केनाभिप्रायेण निवृत्तिं करोति इति। अयमेव विप्रतिषेधः। एवञ्च विप्रतिषिद्धन्तु भवति इति पूर्वपक्षः। न वा प्रसंगसामर्थ्यादन्यत्र प्रतिषेध विषयात् इति वार्तिकम्। न वा एष दोषः, अर्थात् विप्रतिषिद्धन्तु भवति इति नैव वक्तव्यम्। वार्तिके प्रसंगसामर्थ्यात् इत्यस्ति। प्रसंगो नाम विधिः अर्थः। सामर्थ्यात् विधिप्रतिषेधयोः पर्यायो भविष्यति इत्यर्थः। प्रसंगसामर्थ्याच्च विधिर्भविष्यति। कुत्र? प्रतिषेधविषयादन्यत्र। प्रतिषेधसामर्थ्याच्च प्रतिषेधो भविष्यति। कुत्र? विधिविषयादन्यत्र। तदेतत् क्व सिद्धं भवति इत्युक्तं महाभाष्ये। इदानीम् अस्माभिः किमुक्तं? न वा इत्युक्ते सामर्थ्यात् विधिप्रतिषेधयोः पर्यायो भविष्यति इत्युक्तं। क्व सिद्धं भवति इदम् इत्युक्तौ तच्च अप्राप्तविभाषायाम् उपपन्नं भवति। तत्र विधेरनुमानात् विधिपूर्वको निषेधः। अयि भोः, अप्राप्तविभाषायां प्रथमतः कश्चन विधिः अप्राप्तः। अतः प्रतिषेधेन विधेः अनुमानं, तत्र अनुमानप्रमाणेन विधेः ज्ञानं भवति। एवञ्च तत्र विधेरनुमानात् विधिपूर्वको निषेधः। अतस्तत्र विधिप्रतिषेधयोः पर्यायता भवति। प्राप्तविभाषायां तु केवल उभयत्र विभाषायां वा एतत् नोपपद्यते। कुतः? कृतसामर्थ्यः तत्र पूर्वेणैव विधिः इति कृत्वा विधिकल्पना नास्ति। एवञ्च विधिकल्पनायाः अभावात् प्रतिषेधमात्रस्य संप्रत्ययः स्यात्। इदानीम् इदमुच्यते विभाषेति महासंज्ञा क्रियते। उभयोः संज्ञा यथा स्यात् नेति वेति च। अप्राप्तविभाषायां प्रतिषेध्यं नास्तीति वा इत्यनेन विकल्पो भविष्यति। प्राप्तविभाषायां नेति वेति च उभयम् उपस्थितं भवति। तत्र नेत्यनेन प्रतिषिद्धे वेत्यनेन विकल्पो भविष्यति। इदानीम् इदं वार्तिकम् आरभ्यते विधिप्रतिषेधयोः युगपद्वचनानुपपत्तिः इति। न वा प्रसंगसामर्थ्यात् अन्यत्र प्रतिषेधविषयात् इति वार्तिकेन सामर्थ्यात् विधिप्रतिषेधयोः पर्यायो भविष्यति इत्युक्तम्। तन्न युज्यते। विधिप्रतिषेधयोः युगपद्वचनं नोपपद्यते। कथं वा भवद्भिः शुशावा शुशुवतुः शुशुवुः शिश्वाया शिश्वियतुः शिश्वियुः इति रूपाणि उच्यन्ते। तत्र कथं रूपसिद्धिः इति मया उच्यते। श्विधातोः लिटि तिप्रत्यये
परस्मैपदानां नलतुसु स्थल थुसणल्वमाः इति सूत्रेण नलादेशे श्वी आ इति जाते विभाषाश्वेः इति सूत्रेण वकारस्य संप्रसारणे उकारे शु इ इति जाते संप्रसारणाच्च इति सूत्रेण पूर्वरूपे शु इति जाते अर्थात शु आ इति जाते नल प्रत्ययेन योगः शु आ इति जाते लिटि धातोरणभ्यासस्य इति सूत्रेण धातोः द्वित्वे शु शु आ इति जाते हलादिशेषः इति सूत्रेण हलादिशेषे शु शु आ इति जाते अचोयिणिति इति सूत्रेण वृद्धौ शु शौ आ इति जाते एचो यवायावः इति सूत्रेण आवादेशे शुशावा इति रूपं भवति। एवमेव शुशुवतुः शुशुवुः इत्यादीनि। संप्रसारणाभावपक्षे शिश्वाया इति। श्वी धातोः लिटि टिपि नलादेशे श्वी आ इति जाते संप्रसारणाभावपक्षे श्वी इत्यस्य लिटि धातोरणभ्यासस्य इति सूत्रेण द्वित्वे श्वी श्वी आ इति जाते हलादिशेषः इति सूत्रेण हलादिशेषे शि श्वी आ इति जाते अचोयिणिति इति सूत्रेण वृद्धौ शि श्वै आ इति जाते एचो यवायावः इति सूत्रेण आयादेशे शिश्वाया इति रूपं भवति। एवमेव शिश्वाय शिश्वियतुः शिश्वियुः इति। इदानीं शुशावा शुशुवतुः शुशुवुः शिश्वाया शिश्वियतुः शिश्वियुः इत्यादीनि रूपाणि प्रोच्यन्ते अस्माभिः। इदानीं विधि प्रतिषेधयोः एकं वारं संप्रसारण विधिः अपरं वारं संप्रसारण प्रतिषेधः। विधि प्रतिषेधयोः युगपद्वचनं नोपपद्यते। किं कारणं? भवतीति चेन्न प्रतिषेधः इति वार्तिकम्। भवतीति यद्युच्यते प्रतिषेधो न प्राप्नोति। नेति चेन्न विधिः। नेति यद्युच्यते तदानीं विधिर्न सिद्ध्यति। एवञ्च विधि प्रतिषेधयोः कथं युगपद्वचनम् इति पूर्वपक्षः। अत्रेदं समाधानवार्तिकं सिद्धन्तु पूर्वस्योत्तरेण बाधितत्वात् इति। अत्र भाष्यम् एवं वर्तते सिद्धमेतत् कथं पूर्वं विधिम् उत्तरो विधिर्बाधते इति करणो अर्धनिर्देशार्थ इत्युक्तम् इति। कथमिति चेत् उच्यते मया सिद्धन्तु पूर्वस्योत्तरेण बाधितत्वात् इति वार्तिकम् उक्तं किल। वार्तिकस्य अयमाशयः। उभयत्र विभाषासु प्रतिषेधेन समीकृते विषये प्रथमतः प्रतिषेधेन समीकृते विषये पश्चाद्विकल्पः प्रवर्तते। यदि तु पूर्वं विकल्पः प्रवर्तते पश्चात् प्रतिषेधः इति उच्यते तदा विकल्प प्रवृत्तिः अनर्धिकैव स्यात्। विकल्पमुक्त्वा न भवति इति यदि उच्यते तर्हि विकल्पस्य कुत्र चारितार्थ्यम्? अतः प्रथमतः प्रतिषेधेन यः समीकृतः विषयः प्रथमतः अनन्तरं विकल्पः प्रवर्तते इति वक्तव्यम्। अपि च आनुपूर्वी न वा इति वर्तते। अनया आनुपूर्व्या प्रथमतः निषेधः पश्चाद् विकल्पः इति ज्ञायते। आनुपूर्वी च यादृशी संज्ञाविधौ आश्रिता तादृश्येव प्रदेशवाक्येषु आश्रयणीया।
अत्र नवेति विभाषायामिति संज्ञाविधौ न वा इति आनुपूर्वी आश्रित विभाषाश्वेः इत्यादि प्रदेशवाक्येष्वपि सैव आनुपूर्वी आश्रीयते। उभयत्र विभाषार्था च इयं संज्ञा। प्राप्त विभाषायाम् अप्राप्त विभाषायां च संज्ञाकरणस्य अनुपयोगात्। तथा हि प्राप्त विभाषासु पक्षे निवृत्तिः क्रियते, पक्षे प्रवृत्तिः स्थितैव। केनचित् पूर्वसूत्रेण प्राप्ता किल, केनचित् पूर्वसूत्रेण विधिः प्राप्तः किल। एवञ्च प्राप्त विभाषासु पक्षे निवृत्ति मात्रं क्रियते, अप्राप्त विभाषासु च पक्षे कार्यस्य प्रवृत्तिः क्रियते। पक्षान्तरे तु अप्रवृत्तिः स्थितैव। तत्र निवृत्तिः पृथक् रूपेण नैव कार्या इति प्राप्त विभाषासु अप्राप्त विभाषासु च नास्ति विभाषा संज्ञा फलम्। विभाषाश्वेः इत्यत्र विभाषा संज्ञायाः फलम् उच्यते। उभयत्र विभाषासु प्रतिषेधेन समीकृते विषये पश्चाद् विकल्पः प्रवर्तते इत्युक्तं किल। विभाषाश्वेः इत्यत्र यदि विधिमुखेन विभाषाश्रुतिः प्रवर्तते तदा किं स्यात्, शुशावा इत्यादि पित्स्वेव संप्रसारणं विभाषा स्यात्, संप्रसारणाभावे शिश्वाया इति। पित्स्वेवा इति किमर्थं मया उक्तम् इत्युक्तौ, वचिस्वपि यजादीनां किति इति सूत्रेण किति प्रत्यये एव संप्रसारणं नित्यतया विहितम्। पित्सु कित्वाभावात् विधिमुखेन प्रवृत्तिः इत्युक्तौ, विधिमुखेन विभाषाश्रुतिः प्रवर्तते इत्युक्तौ इदं विभाषा संप्रसारणं पित्स्वेव शुशावा इत्यादिष्वेव स्यात्। शुशुवतुः शुशुवुः इत्यादौ कित्सु यजादित्वात् नित्यमेव स्यात्। यदि विभाषाश्वेः इति प्रतिषेधमुखेन तत्र विभाषाश्रुतिः प्रवर्तते तदापि किं स्यात्, कित्स्वेव विकल्पः स्यात्, पित्सु न स्यात् प्राप्तेरेव अभावात्। विभाषा संज्ञाकरणे तु पूर्वं प्रतिषेधे कित्सु प्रवृत्ते पश्चात् विधिमुखेन सर्वत्र अर्थात् पित्सु कित्सु च पक्षे संप्रसारण प्रवर्तनात् इष्टं सिद्ध्यति। अतः विभाषा संज्ञाकरणस्य अवश्यं प्रयोजनं वर्तते। इदमत्र आलोचनीयं, यदा तु प्रतिलक्ष्यं भेदेन विभाषाश्वेः इत्यस्य व्यापारः क्वचित् विधिमुखेन क्वचित् प्रतिषेधमुखेन, तदा संज्ञाकरणमन्तरेणापि सिद्ध्यतीति अशिष्योऽयं योगः इति उच्यते महाभाष्ये। अशिष्यो वा विदितत्वात् इति। एतावत्पर्यन्तं नवेति विभाषा इति सूत्रस्य प्रथमः अंशः मया अध्यापितः।